श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 12 सर्गः। यमरावणयुद्धे रावणजयः। स तस्य तु महानादं श्रुत्वा वैवस्वतः प्रभुः शत्रुं विजयिनं मेने स्वबलस्य च संक्षयम्। स हि योधान् हतान् मत्वा क्रोधसंरक्तलोचनः अब्रवीत् त्वरितं सूतं रथोऽयम् उपनीयताम्। तस्य सूतस्तदा दिव्यम् उपस्थाप्य महारथं स्थितः स च महातेजाः ह्यध्यारोहत तं रथम्। पाशमुद्गरहस्तश्च मृत्युस्तस्याग्रतस्थितः येन संक्षिप्यते सर्वं त्रैलोक्यम् इदमव्ययम्। कालदण्डस्तु पार्श्वस्थः मूर्तिमानस्य चाभवतो यमप्रहरणं दिव्यं तेजसा ज्वलदग्निमत्। तस्य पार्श्वेषु निश्छिद्राः कालपाशाः प्रतिष्ठिताः पावकस्पर्शसङ्काशः स्थितो मूर्तश्च मुद्गरः। ततो लोकत्रयं क्षुब्धम् अकम्पत दिवौकसः कालं दृष्ट्वा तथा क्रुद्धं सर्वलोकभयावहम्। ततः प्रचोदयन् सूतः तानश्वान् रुधिरप्रभान् प्रययौ भीमसन्नादः यत्र रक्षः पतिः स्थितः। मुहूर्तेन यमं ते तु हया हरिहयोपमाः प्रापयन् मनसस्तुल्याः यत्र तत्प्रस्तुतं रणम्। दृष्ट्वा तथैव विकृतं रथं मृत्युसमन्वितं सचिवा राक्षसेन्द्रस्य सहसा विप्रदुद्रुः। लघुसत्त्वतया ते हि नष्टसंज्ञा भयार्दिताः नेह योद्धुं समर्थाः स्म इत्युक्त्वा प्रययुर्दिशः। स तु तं तादृशं दृष्ट्वा रथं लोकभयावहं नाक्षुभ्यत दशग्रीवः न चापि भयमाविशत्। स तु रावणमासाद्य व्यसृजच्छक्तितोमरान् यमो मर्माणि संक्रुद्धः रावणस्योपकृन्तत। रावणस्तु ततः स्वस्थः शरवर्षं मुमोचः तस्मिन् वैवस्वतरथे तोयवर्षमिवाम्बुदः। ततो महाशक्तिशरैः पात्यमानो महोरसी नाशक्नोत् प्रतिकर्तुं सः राक्षसः शल्यपीडितः। एवं नानाप्रहरणैः यमेनामित्रकर्षिणा सप्तरात्रं कृतः संख्ये विसङ्नो विमुखो रिपुः। तदासीत् तुमुलं युद्धं यमराक्षसयोर्द्वयोः जयम् आकाङ्क्षतोर्वीरा समरेष्वनिवर्तिनोः। ततो देवाः सगन्धर्वाः सिद्धाश्च परमर्षयः
प्रजापतिं पुरस्कृत्य समेतास्तद्रणाजिरम् संवर्तैव लोकानां क्रुध्यतोरभवत्तदा राक्षसानां च मुख्यस्य प्रेतानाम् ईश्वरस्य च राक्षसेन्द्रोऽपि विस्फार्य चापम् इन्द्राशनिप्रभम् निरन्तरमिवाकाशं कुर्वन् बाणांस्ततो सृजत् मृत्युं चतुर्भिर्विसिकैः सूतं सप्तभिरर्दयत् यमं शतसहस्रेण शीघ्रं मर्मस्वताडयत् ततः क्रुद्धस्य वदनात् यमस्य समजायत ज्वालामाली स निश्वासः स धूमः कोपपावकः तदाश्चर्यम् अथो दृष्ट्वा देवदानवसन्निधौ प्रहर्षितौ सुसंरब्धौ मृत्युकालौ बभूवतुः ततो मृत्युः क्रुद्धतरः वैवस्वतमभाषत मुञ्च मां समरे यावत् हन्मीमं पापराक्षसम् नैषा रक्षो भवेदद्य मर्यादा हि निसर्गतः हिरण्यकशिपुः श्रीमान् नमुचिः शम्बरस्तथा विसन्धिर्धूमकेतुश्च बलिर्वैरोचनोऽपि च दम्भुः दैत्यमहाराजः वृत्रो बाणस्तथैव च राजर्षयः शास्त्रविदः गन्धर्वाः समहोरगाः ऋषयः पन्नगा दैत्याः यक्षाश्चाप्यप्सरो गणाः युगान्तपरिवर्ते च पृथिवी समहार्णवा क्षयं नीता महाराजा स पर्वतसरिद्रुमा एते चान्ये च बहवः बलवन्तो दुरासदाः विनिपन्ना मया दृष्टाः किमुतायं निशाचरः मुञ्च मां साधु धर्मज्ञा यावदेनं निहन्म्यहम् न हि कश्चिन्मया दृष्टः बलवानपि जीवति बलं मम न खल्वेतत् मर्यादैषा निसर्गतः स दृष्टो न मया कालं मुहूर्तमपि जीवति तस्यैवं वचनं श्रुत्वा धर्मराजः प्रतापवान् अब्रवीत् तत्र तं मृत्युं त्वं तिष्ठैनं निहन्म्यहम् ततः संरक्तनयनः क्रुद्धो वैवस्वतः प्रभुः कालदण्डम् अमोघं तु तोलयामास पाणिना यस्य पार्श्वेषु निखिलाः कालपाशाः प्रतिष्ठिताः पावकाशनिसङ्काशः मुद्गरो मूर्तिमान् स्थितः दर्शनादेव यः प्राणान् प्राणिनाम् अपकर्षति किं पुनः स्पृश्यमानस्य पात्यमानस्य वा पुनः सज्ज्वालापरिवारस्तु निर्दहन्निव राक्षसं तेन स्पृष्टो बलवता महाप्रहरणो स्फुरत् ततो विदुद्रुवुः सर्वे तस्मात् त्रस्तारणाजिरे सुराश्चक्षुभिताः सर्वे दृष्ट्वा दण्डोद्यतं यमम् तस्मिन् प्रहर्तुकामे तु
यमे दण्डेन रावणं यमं पितामहः साक्षात् दर्शयित्वेदमब्रवीत्। वैवस्वत महाबाहो न खल्वमितविक्रमा न हन्तव्यः त्वया तेन दण्डेनैष निशाचरः। वरः खलु मयैतस्मै दत्तः त्रिदशपुङ्गवा सत्वया नानृतः कार्यः यन्मया व्याहृतं वचः। यो हि माम् अनृतं कुर्यात् देवो वा मानुषोऽपि वा त्रैलोक्यम् अनृतं तेन कृतं स्यान्नात्र संशयः। क्रुद्धेन विप्रमुक्तोऽयं निर्विशेषं प्रियाप्रिये प्रजाः संहरते रौद्रः लोकत्रयभयावहः। अमोघो ह्येष सर्वेषां प्राणिनाम् अमितप्रभः कालदण्डो मया सृष्टः पूर्वं मृत्युपुरस्कृतः। तन्न खल्वेषते सौम्य पात्यो रावणमूर्धनि न ह्यस्मिन् पतिते कश्चित् मुहूर्तमपि जीवति। यदि ह्यस्मिन् निपतिते न म्रियेतैष राक्षसः म्रियते वा दशग्रीवः तदा ह्युभयतोऽनृतम्। तन्निवर्तय लङ्केशं दण्डमेतं समुद्यतं सत्यं च मां कुरुष्वाद्य लोकांस्त्वं यद्यवेक्षसे। एवमुक्तस्तु धर्मात्मा प्रत्युवाच यमस्तदा एष व्यावर्तितो दण्डः प्रभविष्णुर्हि नो भवान्। किन्विदानीं मया शक्यं कर्तुं रणगतेन हि न मया यद्ययं शक्यः हन्तुं वरपुरस्कृतः। एष तस्मात् प्रणश्यामि दर्शनादस्य रक्षसः इत्युक्त्वा सरथः साश्वः तत्रैवान्तरधीयत। दशग्रीवस्तु तं जित्वा नाम विश्राव्य चात्मनः आरुह्य पुष्पकं भूयः निष्क्रान्तो यमसादनात्। स तु वैवस्वतो देवैः सह ब्रह्मपुरोगमैः जगाम त्रिदिवं हृष्टः नारदश्च महामुनिः। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 12 सर्गः।